ग्रीवा श्रीकण्ठादिबहुं रुद्रा उपश्रिदाः हे वृक्षेषु सस्पिञ्जरामि ग्रीवा विलोहिताः हे भूतानामधिपतयो विशिखासक्तभक्तिनः हे अन्येषु विविद्यं पिपात्रेषु विपतो जनान् हे पताम्पतिरक्षयैलवृदाय मृदः हे तीर्थानि प्रचरन् त्रिसिखाबन्धो निषङ्गिनः एतावन्तस्य भूयाहुं दश दिशो रुद्राविजक्तिवेम् तेषाहुं सहस्रयो जने वधन्मा जन्मसि मो रुद्रेभ्यो ये पृथिव्यां येऽन्तरिक्षे ये दिव्ये सामन्नं वादो वर्षभितवस्तेभ्यो दश प्रा दश दक्षिण दश